ब्रह्मचर्येण सत्येन ब्रह्मचर्येण व्यायामेनाथ विद्यया व्यायामेनाथ विद्यया देशभक्त्यात्मत्यागेन देशभक्त्यात्मत्यागेन सम्मानार्हः सदा भव। सम्मानार्हः सदा भव। सत्य द्वारा सत्य द्वारा ब्रह्मचर्य द्वारा ब्रह्मचर्य द्वारा व्यायाम द्वारा व्यायाम द्वारा विद्या द्वारा विद्या द्वारा देशभक्ति द्वारा देशभक्ति द्वारा आत्मत्याग द्वारा आत्मत्याग द्वारा ଆମେ ସମ୍ମାନର ଅଧିକାରୀ ହୋଇପାରିବା। ଆମେ ସମ୍ମାନର ଅଧିକାରୀ ହୋଇପାରିବା। ପୁରା ଶ୍ଲୋକ କହିଦିଅ। सत्येन ब्रह्मचर्येण व्यायामेनाथ विद्यया सत्येन ब्रह्मचर्येण व्यायामेनाथ विद्यया देशभक्त्यात्मत्यागेन सम्मानार्हः सदा भव। देशभक्त्यात्मत्यागेन व्यायामेन विद्यया। गद्य द्वारा सत्येन ब्रह्मचर्येण ब्रह्मचर्येण व्यायामेनाथ व्यायामेनाथ विद्यया विद्यया देशभक्त्या देशभक्त्या आत्मत्यागेन आत्म।